श्री दुर्गा स्तोत्रम्। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवीमीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः
स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहं। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहम्। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः
स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। दुर्गां शिवां शान्तिकरी ब्रह्माणि ब्रह्मणः प्रियां सर्वलोकप्रणेत्री च प्रणमामि सदा शिवां। मङ्गलां शोभनां शुद्धां निष्कलां परमां कलां विश्वेश्वरीं विश्वमातां चण्डिकां प्रणमाम्यहं। सर्वदेवमयीं देवीं सर्वरोगभयापहां ब्रह्मेश विष्णुनिमितां प्रणमामि सदा उमां। विन्ध्यस्थां विन्ध्यनिलयां दिव्यस्थाननिवासिनीं योगिनीं योगमातां च चण्डिकां प्रणमाम्यहम्। ईशानमातरं देवी मीश्वरीमीश्वरप्रियां प्रणतोऽस्मि सदा दुर्गां संसाराण्वतारिणीं। य इदं पठते स्तोत्रं शृणुयाद्यापि यो नरः स्वमुक्तः सर्वपापैस्तु मोदते दुर्गया सह। इति श्री शिवरहस्ये श्री दुर्गास्तोत्रं सम्पूर्णम्।